येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणम्य श्रौत्रारन्ती च नैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयम् कृदन्त कृत्यप्रकरणं तत्र गतदिवसे वयं यत्र समापितवन्तः ततः वयम् इदानीम् अग्रे गच्छामः। अग्रिमः विषयः तत्र वयं स्क्रीन् शेर् करिष्यामि। विपूय विनीय जित्या मुञ्च कल्कहलिषु इति सूत्रम् अस्माभिः आरब्धमासीत्। तत्र वयं जानीमः तत्र एकस्य उदाहरणमपि वयं दृष्टवन्तः। विपूय इति अहं च पश्यामि तत्र प्रक्रियामपि वयं कृतवन्तः। तत्र मुञ्च अनन्तरं तत्र कस्मिन् कस्मिन् अर्थे विपूय विनीय जित्या इति शब्दानां निपातनं मुञ्च कल्क हलिषु अर्थेषु इति अस्ति। मुञ्च इत्यर्थे विपूय इति शब्दस्य निष्पादनं, कल्क इत्यर्थे तत्र किमस्ति विपूयो मुञ्चः इति अस्ति, विनीयः कल्कः, तदनन्तरं पुनः जित्यो हलिः इति उदाहरणत्रयं तत्र अस्ति। तत्र पश्यामः वयं तत्र किमस्ति सूत्रम् एकवारं किं सूत्रमस्ति, विपूय इति सूत्रमस्ति खलु। पश्यतु तत्र कथं भवति इति। यदा वयं जानीमः वि इति उपसर्गपूर्वक पूण्यधातु आसीत् पूर्वं पूण्यपवने, तस्य प्रक्रियां वयं कृतवन्तः। तेन कारणेन इदानीम् अहं तस्य प्रक्रियां न वदामि। तत्र द्वितीयम् उदाहरणम् अस्ति विनीयः कल्कः इति अर्थः। कल्कः इति अस्ति। विनीयः कल्कः इत्युक्ते औषधिविशेषः इति अर्थः। पिष्टः औषधिविशेषः इति तत्र किमस्ति, विनीयः कल्कः इति। तत्र अन्यथा पापः अर्थः अपि अस्ति तस्य शब्दस्य। तत्र एवमस्ति, पश्यतु तत्र विनीयः पिष्ट औषधिविशेषः इति अस्ति। पिष्ट औषधिविशेषः इति मनोरमाय पापमिति वा, अन्यथा पापमित्यपि अर्थः भवति शब्दस्य। तर्हि तत्र विनीयः कल्कः इति, कल्कः इत्यर्थे विनीयः इति शब्दः निपात्यते, केप् निपात्यते, केप् प्रत्ययः। तत्र एवमस्ति। तत्र वयं पश्यामः नीन्यप्रापणे इति धातुः अस्ति। तत्र नीन्यप्रापणे इति धातुः। कल्क इति शब्दस्य पिष्टम् इत्यर्थः। कल्क इति शब्दस्य पिष्टम् इत्यर्थः। मम नेट् अद्य किञ्चित् वेगः न्यूनः दृश्यते। अस्तु, धातुः अस्ति नीन्यप्रापणे इति धातुः अस्ति। नीन्यप्रापणे इति धातुः, तस्मात् वि इति उपसर्गः।
नीञ्यप्रापणे इति धातुः दृश्यते अत्र भवतां स्क्रीन् मध्ये इदानीं द्रष्टुं शक्नुवन्ति। अहं न जानामि अद्य किञ्चित् इण्टर्नेट् स्लो अस्ति तेन कारणेन तद् न उद्घाटितं भवति। एकनिमेषः अत्रापि एवमेवं चलति। अस्तु वयम् इतः अग्रे गच्छामः। अहं विवरणं करिष्यामि यदा उद्घाटितं भवति पश्यामः। नीञ्यप्रापणे इति धातु नीञ्यप्रापणे इति धातोः तत्र एवमस्ति वि इति उपसर्गः वि इति उपसर्गपूर्वक नीञ्यप्रापणे इति धातु भवति तत्र। तर्हि तत्र किं भवति इति पश्यामः। नीञ् इति भवति चेत् नकारस्य स्थाने नकारः भवति। तर्हि तत्र नी इति भवति। वि इति उपसर्गः तदनन्तरं पुनः अनेन सूत्रेण तत्र किं भवति तत्र अनेन सूत्रेण केप् निपात्यते। नी धातोः इति अनेन सूत्रेण केप् निपात्यते। केप् प्रत्ययः भवति एवं भवति। वि नी य इति भवति। वि नी य इति भवति। पश्यतु एवं रूपं भवति। विनीय इति रूपं भवति। मिलित्वा विनीय इति भवति। विनीय इति भवति। एवं रूपं भवति। तत्र प्रक्रियायां यदा अधिकं किमपि करणीयं नास्ति, कारणं तद् तत्र स्पष्टता अस्ति। साक्षात् वि नी केप् तदनन्तरं पुनः वि तत्र केप् प्रत्ययस्य यकारः एवं निपात्यते। तत्र केप् प्रत्ययः निपात्य विनीयः इति रूपं भवति। विनीयः पापार्थेपि प्रयुज्यते। विनीयः इति पापार्थेपि प्रयुज्यते। तत्र तावदेव तस्मिन् विषये वक्तव्यमस्ति। तत्र नीञ् धातु तु उद्घाटितमस्ति, भवन्तः द्रष्टुं शक्नुवन्ति। नीञ् प्रापणे इति धातु तद् भुवादिगणतः उभयपदी अस्ति। भवन्तः नयति इति रूपं भवन्तः जानन्ति। नयति नयतः नयन्ति इति, नयते नयेते नयन्ते इत्यपि रूपं भवति नीञ् प्रापणे इति धातोः। तत्र एतत् तु न उद्घाटितं भवति, पश्यामः अनन्तरं। तदनन्तरम् इदानीम् अग्रे वदति जित्यः जित्यो हलिः इति अस्ति। तृतीयः विषयः विपूय विनीय जित्य इति तृतीयः शब्दः। जित्यः हलिः इति तत्र आशयः अस्ति बलेन क्रष्टव्य इत्यर्थः। वयं जानीमः यदा क्षेत्रे यदा तत्र तस्य यदा हलादिचालनानन्तरं तत्र समीकरणं करोति, तत्र समीकरणं बलेन करणे तत्र बलेन क्रष्टव्यम् इत्यर्थः। क्षेत्रसम्बन्धी विषयः। कृष्टसमीकरणार्थं स्थूलकाष्ठं हलिः इति। यदा कृष्टः प्रदेशः भवति, यत्र एकवारं कर्षणं करोति, कर्षणानन्तरं तत्र मृत्तिका इत्यादिकम् इतस्ततः भवति, तदनन्तरम् एक काष्ठम् उपयुज्य तस्य समीकरणं करोति। ये ग्रामेषु निवसन्ति ते जानन्ति। तस्थूलकाष्ठं तस्य नाम हलिः इत्युच्यते। कृष्टसमीकरणार्थं स्थूलकाष्ठं हलिः इत्युच्यते। तर्हि तत्र एवमस्ति। तर्हि तस्मिन् अर्थे यदा हलिः इत्यर्थे जित्यः हलिः इति प्रयोगः भवति। जित्यः हलिः। तर्हि जी धातु अस्ति। जी धातोः इति हलिः इत्यर्थे अर्थात् बलेन क्रष्टव्यम् इत्यर्थे जी विनी तत्र बलेन क्रष्टव्यम् इत्यर्थे जित्यः हलिः इति प्रयोगः भवति। जित्यः हलिः इति प्रयोगः भवति। तत्र एवमस्ति। तत्र धातुः अस्ति जी धातु अस्ति। जी धातोः पश्यतु। जिजये इति धातु अस्ति भुवादिगणे। जिजये इति धातु। जिजये इति धातोः जयति जयतः जयन्ति इति भवन्तः जानन्ति। परस्मैपदी धातु अस्ति। केवलं सत्यमेव जयते इत्यत्र आत्मनेपदी श्रूयते। तदहं पूर्वमेव उक्तवान्। अन्यथा तु जयति इत्येव प्रयोगः भवति। तर्हि अत्र एवमस्ति। एवं प्रयोगः
तदनन्तरं पुनः अग्रे वयं पश्यामः एतस्य प्रक्रियां वयं पश्यामः तत्रापि किमपि तथा विशेषतया किमपि न करणीयं जी धातु तस्मात् अनेन सूत्रेण क्यप्पु भवति चेत् पश्यतु जी तदनन्तरं किं भवति अत्र क्यप्पु भवति चेत् जी जी या इति भवति जी या इति भवति जी या इति भवति चेत् अत्र ह्रस्वस्य पितिकृति तुक् इति सूत्रेण तत्र तुक् आगमः भवति ह्रस्वस्य पितिकृति तुक् इति सूत्रेण तुक् आगमः भवति तुक् आगमः भवति चेत् त इति अवशिष्यते य इति भवति तर्हि तत्र किं रूपं भवति तत्र किं प्रातिपदिकं भवति जित्य इति प्रातिपदिकं भवति एकवारं पश्यामः जी जित्य इति प्रातिपदिकं भवति चित्य इति प्रातिपदिके तत्र प्रथम तत्र प्रातिपदिकसंज्ञा भूत्वा तस्मात् प्रथमा एकवचने सुप्रत्ययः तदनन्तरं सुप्रत्ययस्य ऋत्वे ससजुषोरुः इति ऋत्वे खरवसानयोर्विसर्जनीयः इति विसर्गे किं भवति जित्यः इति रूपं भवति एवं जित्यः इति कृत्यं रूपं निष्पद्यते जि इति धातु तस्मात् क्यप्पु प्रत्ययः य इति अवशिष्यते तत्र जी य जित्य इति भवति रूपं भवति तत्र एतदनन्तरम् अग्रे गच्छामः अग्रिमं तत्र सूत्रमस्ति अग्रिमं सूत्रं किमस्ति एतत् सूत्रम् इदानीं समाप्तं तत्र एवम् एकं विवरणम् इतोपि अस्ति तत्र केवलं एतद् यदि एतस्मिन् अर्थे नास्ति चेत् कथं भवति इत्यपि उच्यते तत्र एकं कानिचन उदाहरणानि अपि तत्र दत्तानि सन्ति तदपि एकवारं वयं पश्यामः तत्र मनोरमा कौमुद्याम् अन्यत्तु विपव्यं विनेयं जेयम् इति भवति इति उक्तं तत्र विनेयं जेयम् इति भवति इत्यर्थः तत्र एतादृशम् उदाहरणानि तत्र भवन्ति तत्र किं किं भवति विपव्यं विनेयं जेयं यदि पूधातोः यदि कः अर्थः मुञ्ज इत्यर्थः नास्ति चेत् किं रूपं भवति विपूय इति न भवति तत्र विपव्य इति रूपं भवति विपव्य इति रूपं भवति तत्र विपव्यम् इति यत् प्रत्ययः भवति तत्र अचो यत् इति वयं जानीमः अचो यत् इति सूत्रेण यत् प्रत्ययः भवति तत्र तत् सरलं यदा वयं पूर्वं दृष्टवन्तः तत्र पू धातु विपू तत्र या अनन्तरं सार्वधातुकार्धधातुकयोः इति गुणः भवति तत्र विपो या इति भवति देन् वान्तोयि प्रत्यये इति सूत्रेण तत्र अवादेशः भवति तर्हि तत्र किं रूपं भवति विपव्यम् इति रूपं भवति भवन्तः स्मरन्ति इति मन्ये अहम् एतत् प्रत्युदाहरणानां वा अन्य उदाहरणानाम् एतत् कर्तुं किञ्चित् अधिकसमयः भवति तथापि एकवारं वदामि विपू य इति भवति पश्यतु विपू य इति अस्ति या इति यत् प्रत्ययः अस्ति अत्र यत् प्रत्ययः अस्ति पुनः सार्वधातुक अर्थधातुकयोः इति गुणः भवति तर्हि पो इति भवति चेत् विपो या इति भवति अत्र यकारादिप्रत्ययः परे अस्ति यकारादिप्रत्ययः परे अस्ति इति कृत्वा वान्तोयि प्रत्यये इति सूत्रेण तत्र ओकारस्य स्थाने अव इति आदेशः भवति तर्हि किं भवति वि प अव अनन्तरं किं भवति य पश्यतु एवं भवति वि प अव य इति भवति एवं भवति चेत् तत्र विपव्य इति रूपं भवति विपव्य इति रूपं भवति विपव्यम् इति किं विपव्य इति प्रातिपदिकं भवति तस्मात् सुप्रत्ययः अमादेशः अमादेशे पूर्वरूपे तत्र किं भवति सुप्रत्ययः अमादेशे पूर्वरूपे विपव्यम् इति रूपं भवति एतत् एवम् एकम् उदाहरणम् अहं दर्शितवान् विपव्यमिति एतत् यदि मुञ्ज इति अर्थः नास्ति चेत् अनन्तरं
नी धातोः विनि विनि वि उपसर्गपूर्वक नी धातोः यदि कल्क इति अर्थः नास्ति तर्हि किं रूपं भवति विनेयम् इति रूपं भवति विनेयम् इति रूपं भवति तत्रापि एवमेव यत् प्रत्ययः भवति वि नि यत् भवति गुणः भवति वि ने यत् भवति एवं भवति तदनन्तरं पुनः जी या इत्यत्र जेयम् इति भवति एतानि उदाहरणानि जेयम् इति वयं पूर्वं दृष्टवन्तः वयं कृतवन्तः तं रूपं निष्पादितवन्तः एतावत्पर्यन्तम् अस्माकम् अभवत् एकवारम् अहं पश्यामि अत्र आगच्छति वा इति अग्रिमं सूत्रं प्रति वयं गच्छामः इदानीम् अग्रिमं सूत्रं किमस्ति प्रत्यपिभ्यां ग्रहेः इति सूत्रम् प्रत्यपिभ्यां ग्रहेः इति सूत्रमस्ति पश्यामः वयम् अत्र केचन तत्र प्रत्यपिभ्यां ग्रहेः छन्दसि इति कुत्रचित् अस्ति प्रत्यपिभ्यां ग्रहेः इति कुत्रचित् अस्ति तत्र काशिका ग्रन्थे तु तत्र काशिकाकारः प्रत्यपिभ्यां ग्रहेः छन्दसि इत्येव अयम् इदम् एषः प्रयोगः छन्दसि भवति इति केषाञ्चन मतं परन्तु कौमुदीकारः तु प्रत्यपिभ्यां ग्रहेः इत्येव वदति अनन्तरं तद् वार्तिकं दर्शयति तस्य कृते छन्दसि इति वक्तव्यम् इति तर्हि तत्र पश्यामः वयं प्रत्यपिभ्यां ग्रहेः इति अस्ति सूत्रं तत्र प्रति अपिभ्याम् इति प्रथमः शब्दः ग्रहेः इति द्वितीयः शब्दः अत्र एतदनुसारं छन्दसि इत्यपि शब्दः अस्ति छन्दसि इति तृतीयः शब्दः एवं पदत्रयमस्ति प्रति अपिभ्यां ग्रहेः अनन्तरं छन्दसि इति परन्तु अहं वारं वारं तद् वदामि कौमुद्याम् एषः एतत् मतं नास्ति कौमुद्यां तु एतत् काशिकानुसारम् अस्ति कौमुद्यां तु केवलं प्रत्यपिभ्यां ग्रहेः इत्येव अस्ति सूत्रं भवन्तः द्रष्टुं शक्नुवन्ति पश्यतु अत्र प्रत्यपिभ्यां ग्रहेः इत्येव सूत्रमस्ति तदनन्तरम् एकं वार्तिकमस्ति छन्दसि इति वक्तव्यम् इदं एषः नियमः केवलं छन्दसि प्रवर्तते लौकिकव्यवहारेषु एषः प्रयोगः तु नास्ति इति कौमुदीकारः इति एवं वार्तिकं स्वीकृत्य परन्तु काशिकायां तु तथा नास्ति काशिकायां तु पूर्णं तत्र पश्यतु तत्र छन्दसि इति वार्तिकम् इदं वक्तव्यम् इति वृत्तिकृता प्रक्षिप्तं तत्र एवमस्ति एनिवे वयम् अग्रे गच्छामः प्रति अपिभ्याम् इति अस्ति तत्र प्रति अपि इति उपसर्गद्वयं तस्मात् ग्रह धातु प्रति अपि इति उपसर्गद्वयं तस्मात् ग्रह धातोः ग्रहेः किं भवति तत्र केप्पु प्रत्ययः भवति इत्यर्थः तत्र प्रतिश्च अपिश्च तेषाम् इतरेतरयोगद्वन्द्वः द्वन्द्वसमासः तत्र अस्ति किमस्ति प्रतिश्च अपिश्च तेषाम् इतरेतरयोगः प्रत्यपि इति शब्दः प्रत्यपि ताभ्यां प्रत्यपिभ्याम् इति ताभ्यां प्रत्यपिभ्याम् इति तत्र विग्रहवाक्यं ग्रहेः इति भवन्तः जानन्ति ग्रहि शब्दस्य तत्र पञ्चम्यन्तं रूपं ग्रहेः इति पञ्चमी तस्मात् प्रत्यये परे इति सप्तमी एकवचनं भवति पञ्चमी एकवचनं पञ्चम्यन्तं रूपमेव योग्यं भवति कारणं तदेव तत्र प्रत्ययः भवति तस्मात् केप्पु प्रत्ययः भवति अत्र तु सप्तमी इति दृश्यते ग्रहेः अस्तु तत्र केप् इति अनुवर्तते केप् इति कुतः अनुवर्तते एतद् भवन्तः जानन्ति इदानीं पश्यतु वदस्वपि केप् इति सूत्रं तत्र अस्ति तदनन्तरं कृत् इति अधिकारः तदपि अस्ति प्रत्ययः परश्च आद्युदात्तश्च कृत्याः धातोः एते सर्वे यथा पूर्वम् अधिकाराः यदा वयं पूर्वसूत्रेषु यथा दृष्टवन्तः तद्वत् अधिकाराः काशिकायां पश्यामः प्रति अपि इत्येवं पूर्वात् ग्रहेः केप्पु प्रत्ययः भवति छन्दसि विषये इति तदेव काशिकाकारः छन्दसि इति सूत्रस्य भागरूपेण स्वीकृतवान् अस्ति परन्तु कौमुदीकारः विशेषतया तत्र वार्तिकेण तत् साधयति
वार्तिकमस्ति तत्र तत् साधयति एनिवे सूत्रार्थः स्पष्टः प्रति अपि पूर्वात् ग्रहधातोः केप् प्रत्ययः भवति इति अस्ति तर्हि तत्र किमस्ति उदाहरणद्वयं तत्र अस्ति प्रतिगृह्यं प्रति अपिगृह्यम् इति तत्र वार्तिक तत्र उदाहरणद्वयं प्रतिगृह्यम् अनन्तरं तत्र किमस्ति अपिगृह्यम् इति प्रतिपूर्वक ग्रहधातु अस्ति ग्रहधातु कस्मिन् अर्थे अस्ति ग्रहधातु उपादाने इति अर्थे भवति ग्रह इति धातु पश्यामः वयं ग्रह उपादाने इति धातु इदानीं दृश्यते ग्रह उपादाने क्रियादिगणे अस्ति ग्रह उपादाने इति उभयपदी अस्ति स्वरित इत् अस्ति स्वरित इत् धातु अस्ति स्वरित इत् अस्ति इति कृत्वा क्रियादि ओ अरे एषः तु बहु विलम्बेन उच्चारणं कदाचित् अहं कमाण्ड् दत्तवान् परन्तु इदानीमेव तस्य कमाण्ड् सः प्राप्तवान् सः इदानीम् उच्चारणं करोति अस्तु नाम ग्रह इति अस्ति ग्रह धातु ग्रह उपादाने इति अस्ति तत्र पश्यामः उभयपदी सकर्मक धातु सेट् अस्ति गृह्णाति गृह्णीतः गृह्णन्ति गृह्णासि गृह्णीतः गृह्णीत गृह्णामि गृह्णीवः गृह्णीमः इति एकं रूपम् अपरमत्र दृश्यते गृह्णीते गृह्णाते गृह्णन्ते गृह्णीषे गृह्णाते गृह्णन्ते गृह्णे गृह्णा गृह्णीमहे गृह्णीमहे इति तत्र रूपं भवति एवम् एतस्य धातुपरिचयः ग्रहधातु तर्हि ग्रहधातोः किं भवति इति पश्यामः इदानीम् अस्माकं हस्ते किं किम् अस्ति प्रति इति उपसर्गः अस्ति प्रति इति उपसर्गः तदनन्तरं किं भवति ग्रह इति धातु ग्रहधातु अस्ति तदनन्तरं पुनः तत्र अनेन सूत्रेण तत्र केप् प्रत्ययः विधीयते अहं केप् पूर्णं न करिष्यामि अहं ग्रह इति प्रतिग्रह या इति अस्ति प्रतिग्रह या इति केप् प्रत्ययः अस्ति या इति बहुत्र दृश्यते केप् ण्यत्तपि या एव भवति यत्तपि या एव भवति तेन कारणेन भवता ज्ञातव्यम् अत्र केप् प्रत्ययः विधीयते तर्हि तत्र किं भवति ग्रह उपादाने इति अस्ति तत्र एकं सूत्रं वयं पूर्वं दृष्टवन्तः तत्र एकं सूत्रमस्ति वयम् एतत् उद्घाटयति चेत् अहं पश्यामि एकनिमेषम् पश्यतु एतत् सूत्रम् एतेन सूत्रेण तत्र किं भवति सम्प्रसारणविधायकं सूत्रमस्ति रेफस्य तत्र उद्घाटयितुं समयं पश्यतु अत्र एकं दीर्घं सूत्रमस्ति अत्र ग्रहि ज्या वै व्यधि वष्टि विचति वृश्चति पृच्छति भृज्यतीनां ङिति च इति सूत्रमस्ति तत्र ग्रहि ज्या वै व्यधि वष्टि विचति वृश्चति पृच्छति भृज्यतीनां यदा एतेषां सर्वेषां धातूनां तत्र किं भवति सम्प्रसारणं विधीयते रेफस् तत्र ग्रह उपादाने ज्यावयोहानौ वेणु यदा व्यथताडने वशकान्तौ व्यच व्याजीकरणे ओवश्चू चेतने प्रच्छ जिप्सायां तदनन्तरम् एते सर्वे धातवः भ्रश्च पागे इति एते सर्वे भृज्यति पर्यन्तं पश्यतु एतेषां सर्वेषाम् इति किं भवति तत्र धातूनां इति प्रत्यये परतः तत्र कति च सम्प्रसारण चकारात् कति च सम्प्रसारणं भवति इति तत्र किं भवति रेफस्य सम्प्रसारणं भवति किति ङिति च परतः इति तत्र एवमस्ति तर्हि तत्र एवमस्ति ग्रहधातु अत्र अस्ति ग्रहधातु अत्र अस्ति इति कृत्वा तत्र किं भवति अत्र सम्प्रसारणं भवति चेत् कथं भवति प्रति इति प्रति सम्प्रसारणे तु किं भवति गृह इति भवति
गृह इति भवति न तत्र रेफस्य सम्प्रसारणं भवति चेत् ऋकारः भवति ऋकारः भवति चेत् तत्र किं भवति प्रतिगृह इति भवति प्रतिगृह रेफस्य सम्प्रसारणे सति किं रूपं तत्र कथं भवति ऋकारः भवति रेफस्य सम्प्रसारणेन ऋकारः भवति ऋकारः भवति अनन्तरं य इति भवति य इति भवति चेत् प्रतिगृह य इति भवति सम्प्रसारणं नाम रेफस्य स्थाने ऋकारः भवति यदा इको एणचि तस्य विपरीतं भवति अत्र तदनन्तरं किं भवति यदा सम्प्रसारणं भवति चेत् इतोपि अस्ति खलु तत्र अकारोपि अस्ति तत्र ग्रा इति अस्ति खलु तस्य अकारः तु अस्ति एव तत्र ग्रा इति अस्ति रेफस्य स्थाने ऋकारः आगतः अकारः तु अस्ति एव तर्हि पुनः सम्प्रसारणाच्च इति सूत्रेण किं भवति सम्प्रसारणाच्च इति सूत्रेण तत्र किं भवति तत्र पूर्वरूप एकादेशः भवति पूर्वरूप एकादेशः भवति चेत् एवं भवति राइट अनन्तरं य इति भवति प्रतिगृह्य इति रूपं भवति प्रतिगृह्य इति रूपं भवति प्रतिगृह्य प्रतिगृह्य इति प्रातिपदिकं प्रतिगृह्य इति प्रातिपदिकात् पुनः सुप्रत्ययः सुप्रत्यये तस्य पुनः अमादेशे तथा पूर्वरूपे किं रूपं भवति प्रतिगृह्यम् इति रूपं भवति प्रतिगृह्यम् इति रूपं भवति एवं भवति तत्र एतत् रूपं भवति प्रतिगृह्यम् इति नपुंसकलिङ्गं रूपं भवति राइट अपिगृह्यम् इति समानमेव अस्ति तत्र विशेषतया किमपि करणीयं नास्ति अपिगृह्यम् इत्यस्य केवलं तस्य अपि इति करणीयं तर्हि तत्र रूपं भवति बस् प्रतिगृह्यम् इत्यस्य स्थाने अपि इति करोति अपिगृह्यम् इति रूपं भवति अपिगृह्यम् इत्यपि अभवत् राइट तत्र अपिगृह्य एवं अपिगृह्यम् इति द्वितीयं रूपम् एवं तत्र उदाहरणद्वयं तत्र अस्ति अर्थात् प्रत्यय उपसर्गद्वयं तत्र दत्तम् इति कृत्वा तस्य उदाहरणद्वयमस्ति प्रतिगृह्यम् अपिगृह्यम् इति वार्तिककारः छन्दसि इति वक्तव्यम् इति उक्तवान् परन्तु मया पूर्वमेव प्रतिपादितं वार्तिककारस्य मतम् उक्तवान् तत्र एतेन कारणेन सूत्रे तु तत्र स्पष्टं तत्र अस्ति तर्हि एवम् अभवत् इदानीं छन्दसि इति तु वक्तव्यं प्रतिगृह्यम् अपिगृह्यम् इति अस्ति तर्हि तत्र एकनिमेषः सूत्रं पश्यामः राइट तर्हि अत्र किमस्ति इदानीम् अग्रे किं चिन्तनीयमस्ति अस्माभिः अन्यथा किं भवति अर्थात् यदा छन्दसि इति उक्तं तर्हि लोके कथं प्रयोगः भवति इति सिद्धान्तकौमुदीकारः लौकिकप्रयोगमपि दृश्यते प्रदर्शयति लोके तु कथं रूपं भवति प्रतिग्राह्यम् अपिग्राह्यम् इति रूपं भवति लौकिकप्रयोगेषु प्रतिग्राह्यम् अपिग्राह्यम् इति रूपं भवति प्रतिग्राह्यम् अपिग्राह्यम् तत्र किमस्ति ग्रह धातु अस्ति ग्रह धातोः ण्यत् प्रत्ययः भवति ऋहलोर्ण्यत् इति सूत्रेण ण्यत् प्रत्ययः भवति ण्यत् प्रत्ययः भवति चेदपि एवमेवं भवति तत्र किमपि नास्ति तत्र केवलम् अत्र वैशिष्ट्यं नाम किं भवति अत्र गृह न भवति एवमेवं भवति ग्रह या तदनन्तरं पुनः अग्रे या भवति तत्र वृद्धि भवति तत्र ग्रा इति भवति तत्र अकारस्य वृद्धि भवति अत उपधायाः इति सूत्रेण तत्र किं भवति अत उपधायाः इति सूत्रेण तत्र एवं भवति अपिग्राह्य इति शब्दः भवति अपिग्राह्य इति भवति ग्रह इत्यस्य स्थाने तत्र किं भवति ग्रह इत्यस्य स्थाने अत उपधायाः इति उपधा वृद्धिः भवति वृद्धि भवति चेत् अपि ग्रा इति भवति अपिग्राह्य इति प्रातिपदिकं भवति तस्मात् पुनः अपिग्राह्यम्
इति तत्र रूपं सिद्धरूपं भवति प्रथम एकं। एवं प्रतिग्राह्यम् इति रूपद्वयं भवति। तदेव लोके तु आचार्यः कौमुदीकारस्य तदस्ति लोके तु प्रतिग्राह्यम् अपिग्राह्यम् इति। लोके तु प्रतिग्राह्यम् अपिग्राह्यम् इति लौकिकप्रयोगः। वैदिकप्रयोगः प्रतिगृह्यम् अपिगृह्यम् इति वैदिकप्रयोगः इति प्रयोगद्वयं दर्शितम् इति एतत् सूत्रम् इदानीम् अत्र समाप्तम्। अग्रे गच्छामः। तत्र अग्रिमं सूत्रमस्ति पदास्वैरि बाह्यापक्षेषु इति सूत्रमस्ति। तत्र तत्र एवं पश्यामः। तत्र सूत्रमेकवारं किमस्ति सूत्रं पदास्वैरि इति अस्ति खलु। पदास्वैरि बाह्यापक्षेषु च इति सूत्रं। तत्र एकवारं सूत्रं पश्यतु। तत्र पदं च अस्वैरी च पदं च अस्वैरी च बाह्या च पक्ष्यश्च इति। तत्र पद अस्वैरि बाह्यापक्ष्य इति तत्र चत्वारः शब्दाः सन्ति तस्य अन्तर्गत। पद अस्वैरि बाह्या पक्ष्य इति। एते पक्ष्याश्च पदास्वैरि बाह्यापक्ष्याः इति अस्ति। तेषु इति सप्तमी बहुवचनं। किं पदास्वैरि बाह्यापक्षेषु इति। तत्र पद अस्वैरि बाह्या पक्ष्य एतेषां द्वन्द्वसमासः। तस्मात् पुनः सप्तमी बहुवचनं। च इति अव्ययं। च इति अव्ययं ग्रहेः इति अनुवर्तते। अत्र पूर्वसूत्रात् प्रत्यभिभ्यां ग्रहे छन्दसि इति सूत्रात् ग्रहेः इति अनुवर्तते। ग्रहधातोः इत्यर्थः। तत्र अनन्तरं पुनः क्यप् प्रत्ययः। तदनन्तरं कृत अधि प्रत्ययः परश्च आद्युदात्तश्च इति सर्वं तत्र अनुवृत्ति भवति। तत्र एतेषु अर्थेषु केषु अर्थेषु पद इति पदं यदा यदा व्याकरणे वयं वदामः खलु पदम् इति तदेव पदमस्ति। पदम् अस्वैरि इत्युक्ते परतन्त्रः। अस्वैरि नाम परतन्त्रः। यत्र स्वैरव्यवहारः नास्ति सः स्वैरी नास्ति। स्वैरी इत्युक्ते यस्य स्वातन्त्र्यमस्ति सः स्वैरी। यः परतन्त्रः भवति सः अस्वैरी इत्यर्थः भवति। इति अस्वैरी इत्यस्य परतन्त्रः इत्यर्थः। तदनन्तरं पुनः तृतीयः शब्दः बाह्यः इत्युक्ते बाह्य इति बहिः इत्यर्थे बहिर्भागे इत्यर्थे बाह्य। पक्ष्य इति शब्दः अस्ति। पक्षशब्दस्य पक्षे भवः इति पक्ष्यः। पक्षे भवः इति यदा यस्य पक्षं करोति इति वदति खलु एक पार्श्वे यदा एक साइड इति तत् पार्श्यल् इति तादृश पक्षे भवः इति पक्ष्य इति। एते चत्वारः अर्थाः सन्ति अत्र पद अस्वैरि बाह्य पक्षेषु अर्थेषु। तत्र किं भवति पदे अस्वैरिणि बाह्यायां पक्षे च अर्थे ग्रहेः धातोः क्यप् प्रत्ययः भवति इति सूत्रार्थः। मुद्रणदोषः अस्ति अत्र चर्थे इति च अर्थे इति अस्ति करणीयं। तत्र किमस्ति पदे अस्वैरि इत्यर्थे बाह्यार्थे पक्षे च अर्थे ग्रहेः धातोः क्यप् प्रत्ययः भवति। तत्र सूत्रार्थः स्पष्टः। क्यप् प्रत्यय विधायकं सूत्रं कस्मिन् अर्थे पदे अस्वैरिणि बाह्यायां पक्षे च अर्थे इति अर्थः। सिद्धान्तकौमुद्यां तत्र विशेषतया अर्थः न दत्तः। किमर्थं तत् स्पष्टमस्ति इति कृत्वा तत्र बालमनोरमायां तत्र एतस्य अर्थः दत्तः। पदास्वैरि इति तत्र पश्यतु। अत्र पद अस्वैरि बाह्यापक्षे येषु अर्थेषु ग्रहेः क्यप् इत्यर्थः इति बालमनोरमायां तस्य विवरणम् अस्ति। सिद्धान्तकौमुद्यां तु अर्थः नास्ति। अस्तु नाम एकैकं वयम् उदाहरणं पश्यामः। तत्र प्रथममस्ति अवगृह्यं पदम् इति। तत्र अवगृह्यं करणीयं। यदा वयं जानीमः अवग्रहः इति अस्ति खलु। यत्र कुत्रचित् पदानां यदा पूर्वरूप एकादेशः भवति
तत्र अवग्रहः क्रियते। पूर्वरूप एकादेशः भवति चेत् किं भवति? यदा यदा उदाहरणाय एवं पश्यतु, अतो अम् इति अस्ति। अतो अम् इति अस्ति चेत् तत्र एकनिमेषः, अत्र कुत्रापि अस्ति तस्य अवग्रहः नाम प्रश्लेषः। एवम् एतदस्ति अवग्रहः, एतदस्ति अवग्रहः। अवग्रहः नाम प्रश्लेषः। यदा यादृशम् एतद् इदानीम् अवगृह्यं पदमस्ति। एतत् अवगृह्यं पदमस्ति। एतत् अर्थात् यत्र पदयोः मध्ये यदा समासः भवति, सन्धिः भवति, तदनन्तरम् एवं दर्शयति अवगृह्यं पदम् इत्युच्यते। तत्र एतद् अवगृह्यम् अथवा प्रश्लेषः इत्यपि उच्यते। एतस्य चिह्नस्य नाम प्रश्लेषः इत्यपि उच्यते। तर्हि अवगृह्यम् अवग्रहयोग्यं पदम् इत्यर्थः। अवगृह्यं पदम् इत्युक्ते अवग्रहयोग्यं पदम् इत्यर्थः। तर्हि तत्र किमपि नास्ति। तत्र एतत् सर्वं पूर्वं यथा उक्तं तदेव भवति। अव इति उपसर्गः, अव इति उपसर्गात् ग्रह इति धातु, ग्रह इति धातु, तस्मात् क्यप् प्रत्ययः एवं भवति। पश्यतु, एतत् स्पष्टम्। इतः पूर्वं यथा कृतं तदेव अस्ति। केवलम् अत्र प्रक्रियायाम् उपसर्गस्य भेदः अस्ति, अन्यः कोऽपि भेदः नास्ति। यदा अपि इत्यस्य स्थाने अत्र अव आगतं, सूत्रं परिवर्तितं। पदा अस्वैरि बाह्यापक्षेषु च इति सूत्रेण तत्र किं भवति? पक्षेषु च इति सूत्रेण तत्र क्यप् प्रत्ययः भवति। क्यप् प्रत्ययानन्तरम् अव इति, तदनन्तरं पुनः पूर्वोक्तं यथा पूर्वोक्तप्रकारेण तत्र गृ इति, तत्र ग्रहिज्या इति सूत्रेण तत्र सम्प्रसारणं भवति। सम्प्रसारणानन्तरं तत्र किम् अस्ति? य इति भवति। पश्यतु, एवं रूपं भवति। अनन्तरं पुनः किं भवति? नेक्स्ट स्टेप् मध्ये अव इति भवति। तदनन्तरं पूर्वरूप एकादेशः भवति। पूर्वरूप एकादेशः भवति चेत् केवलं गृ इत्येव अवशिष्येत। तत्र पुनः हकारः भवति, तदनन्तरं पुनः यकारः भवति। एवम् अवगृह्यम् इति रूपं भवति। इति प्रातिपदिकम्। अवगृह्य इति प्रातिपदिकं। तस्मात् सुप्रत्यये अमादेशे पूर्वरूपे अवगृह्यम् इति रूपं भवति। तावदेव अस्ति तत्र वक्तव्यम्। इति प्रथममस्ति अवगृह्यं पदम् इति। अर्थात् अवग्रह कर्तुं योग्यं पदम् इत्यर्थः। अवग्रहं कर्तुं योग्यं पदम् इत्यर्थः। तदनन्तरं पुनः द्वितीयः शब्दः अस्ति, तत्र दत्तः अस्ति। तत्र गृह्यकाः शुकाः इति अस्ति। गृह्यकाः शुकाः इति अस्वैरी इत्यर्थे, अस्वैरी इत्यर्थे भवति। अस्वैरी इत्युक्ते अहं पूर्वमेव उक्तवान्, अस्वैरी नाम किमस्ति? अस्वैरी परतन्त्रः। अस्वैरी परतन्त्रः। अस्वैरी इत्युक्ते परतन्त्रता दर्शयति। यदा गृह्यकाः शुकाः, गृह्यकाः शुकाः पञ्जरादिबन्धनेन परतन्त्रीकृताः इत्यर्थः। वयं जानीमः, यदा गृहेषु पञ्जरेषु शुकान् स्थापयति ते गृह्यकाः शुकाः। किमर्थं? ते पञ्जरादिबन्धनेन परतन्त्रीकृताः इत्यर्थः। परतन्त्रीकृताः इत्यनेन तेषां स्वातन्त्र्यं नास्ति, स्वैरता नास्ति। अस्वैरी इति पञ्जरादिबन्धनेन परतन्त्रीकृताः इत्यर्थः। गृह्यकाः शुकाः इति अस्ति। तत्र कथमस्ति? एवमेवं तत्रापि गृह्यकाः शुकाः इति गृह्यधातु ग्रहधातोः तत्र एवमस्ति। अनुकम्पार्थे तत्र क इति प्रत्ययः अस्ति। तत्र अनुकम्पायाम् इति सूत्रमस्ति, दर्शयामि। एवमेकं सूत्रमस्ति अनुकम्पायाम् इति तद्धितं सूत्रं। तत्र अनुकम्पायाम् इति अस्ति। एतेन सूत्रेण तिङः च अनुकम्पायां प्रातिपदिकात् तिङः च किं भवति? कप् प्रत्ययः विधीयते अनुकम्पार्थे। तस्य दया अस्ति तस्य उपरि। गृह्यकाः इति, गृह्याः इति न, गृह्यकाः इति अनुकम्पां दर्शयति। गृह्यकाः इति एवं तत्र एवम् एतस्य प्रयोगः भवति। यदा
अनुकंपितः पुत्रः इत्यादि प्रयोगः भवति। अनुकंपितः बुभुक्षितः इत्यर्थे बुभुक्षितकः इति प्रयोगः। अनुकंपितः वत्सः इत्यर्थे वत्सकः इति प्रयोगः। अनुकंपितः दुर्बलः इत्यर्थे दुर्बलकः इति प्रयोगः भवति। अर्थात् तत्र तिङन्तेभ्यः अपि एवं भवति। पश्यतु, विश्वसिति विश्वसित् अकच् इ विश्वसितकि इति रूपं भवति तत्र। अर्थात् एवम् एतादृश अर्थे यदा कप् प्रत्ययः तत्र दौर्बल्यं दर्शयति, दुर्बलतां दर्शयति, तत्र अनुकम्पां दर्शयति। तत्र अनुकम्पायाम् इति तत्र सूत्रं तद्धितप्रकरणे तद्धितविषयः अस्ति एषः। अत्र किं भवति, ग्रहधातु भवति। ग्रह इति धातु, ग्रहधातोः तत्र केप् प्रत्ययः भवति। केप् प्रत्ययः भवति चेत् अनन्तरं तत्र एवम् एतदपि भवति, केप् प्रत्ययः अपि भवति। तदा गृह्य इति शब्दः भवति। गृह्य इति अन्य सर्वं यथा पूर्वम्। इदानीम् अहं तथा विवरणं न करिष्यामि, भवन्तः जानन्ति। ग्रह यदा सम्प्रसारणम् इत्यादिकं, तर्हि केवलं एवं भवति। गृह्य इति भवति। गृह्य ततः क इति प्रत्ययः भवति इति गृह्य इति भवति। गृह्य इति प्रत्ययः भवति। गृह्यक इति भवति। गृह्यक। गृह्यकाः शुकाः इति अस्ति। बहुवचनमस्ति इति कृत्वा तत्र कः प्रत्ययः भवति, जस् प्रत्ययः भवति प्रथमा बहुवचने। तर्हि कृत्तद्धितसमासः स इति प्रातिपदिकसंज्ञा भवति। तदनन्तरं जस् प्रत्ययः भवति। जस् प्रत्ययः भवति चेत् जस् प्रत्ययस्य जकारस्य लोपः भवति। तर्हि किम् अवशिष्यते, अस् इति अवशिष्यते। तदनन्तरं पुनः पूर्वरूपे तत्र प्रथमयोः पूर्वसवर्णः इति सूत्रेण पूर्वसवर्ण ककारः गतः। अस्तु, गृह्यकाः इति भवति। गृह्यकास्, गृह्यकाः, गृह्यकास्। अस्तु, भवन्तः जानन्ति गृह्यकास् इति भवति। भवन्तः जानन्ति। इदानीम् अहं तावत् अधिकं न करिष्यामि। गृह्यकास्, गृह्यकाः इति रूपं भवति। तत् टेक्स्ट् मध्ये गृह्यकाः इति रूपम् अस्ति। पश्यन्तु भवन्तः। बाह्यायां ग्रामगृह्या सेना इति। बाह्यायाम् इत्यस्मिन् अर्थे अग्रिममस्ति। बाह्यायाम् इत्यर्थे ग्रामगृह्या सेना इति अस्ति। ग्रामबहिर्भूता इत्यर्थः। ग्रामगृह्या इत्युक्ते ग्रामबहिर्भूता। यथा सर्वं भाषायाः वैशिष्ट्यं, भाषायाः कथं प्रयोगाः भवन्ति इत्यस्य वैशिष्ट्यमस्ति। तत् सर्वं विशेषप्रयोगाः। यदा ग्रामबहिः भूता इत्यर्थः, ग्रामबहिः भूता सेना इत्यर्थे बाह्यायाम् इति अस्ति। बाह्यायाम् इति, बाह्यायाम् इत्यर्थे ग्रामगृह्या सेना इति प्रयोगः। ग्रामगृह्या सेना। तत्र इदानीं किमपि न करणीयं। पूर्वोक्तप्रकारेणैव ग्रहधातु ग्राम इति शब्दः पूर्वं भवति। ग्राम ग्रह इति भवति। ग्राम ग्राम अनन्तरं ग्रह इति भवति। ग्राम इति शब्दात् किं भवति, ग्रह इति भवति। ग्रह इति भवति। तत्र एवं सर्वप्रक्रियाः भूत्वा किं रूपं भवति, तत्र ग्राम गुरु ग्रामगृह्यम् इति रूपं भवति। ग्रामगृह्य ग्रामगृह्यम् इति रूपं भवति। यदा सम्प्रसारणम् इत्यादिकं यथा पूर्वं भवति, यथा पूर्वं सम्प्रसारणादिकं भवति, तत्र विशेषतया तत्र किमपि वक्तव्यं नास्ति। ग्रामगृह्यम् इत्येव अस्ति। रैट्। तदनन्तरम् अग्रिमम् उदाहरणं किमस्ति, अन्तिमम्। अत्र एकः विशेषः अस्ति। अत्र बाह्या इति स्त्रीलिङ्गनिर्देशः। कुत्र, सूत्रे बाह्या इति अत्र स्त्रीलिङ्गनिर्देशः। स्त्रीलिङ्गनिर्देशः अस्ति इति कृत्वा किं भवति, स्त्रीलिङ्गनिर्देशात् पुं नपुंसकयोः न। अर्थात् एषः प्रयोगः पुल्लिङ्गे वा नपुंसकलिङ्गे नास्ति इत्यर्थः। किमर्थं,
तत्र सूत्रे बाह्या इति स्त्रीलिङ्गनिर्देशः कृतः अस्ति। बाह्या इति स्त्रीलिङ्गनिर्देशः कृतः अस्ति इति। तेन अत्र स्त्री नपुंसकल पुल्लिङ्ग नपुंसकलिङ्गयोः एतस्य प्रयोगः न भवति। पश्यतु अत्र भवन्तः, तत्र बाह्या इति प्रयोगः स्त्रीलिङ्गप्रयोगः दत्तः अस्ति। अन्यथा सामान्यतः प्रातिपदिकेनैव चालय, प्रातिपदिकमेव भवति सामान्यतः सूत्रेषु। विभक्ति यत्र भवति चेत् तद् विभक्तिनिर्देशः अस्ति। तत्र ग्राम नगरगृह्य ग्रामगृह्या ग्रामगृह्या सेना नगरगृह्या सेना इत्यादि तत्र अस्ति। अतः ग्राम नगराभ्यां बहिर्भूता इत्यर्थः। स्त्रीलिङ्गनिर्देशात् किमस्ति? स्त्रीलिङ्गनिर्देशात् अन्यत्र न भवति इत्यर्थः। स्त्रीलिङ्गः निर्देशात् अत्र अन्यत्र न भवति इत्यपि अस्ति। पक्षे भवः पक्ष्यः। इदानीम् अग्रिमः विषयः, अन्तिमम् उदाहरणं। तत्र पक्षे भवः पक्ष्यः। पक्षे भवः इति तत्र पक्ष्यः इति भवति। पक्ष्यशब्दः पक्षे पक्ष्यः इति भवति। तत्र एवमस्ति, पक्षशब्दात् दिगादिभ्यो यत् इति सूत्रमस्ति। तेन सूत्रेण यत् प्रत्ययः भवति तर्हि यत् प्रत्ययः भूत्वा पक्ष्य इति शब्दः भवति। तत्र आर्यैः गृह्यते आर्यगृह्यः इत्यर्थः। अत्र उदाहरणं दत्तमस्ति। आर्यैः तत्र पक्षशब्दस्य व्युत्पत्ति तत्र अस्ति। पक्षे भवः पक्ष्यः इति अस्ति। तत्र पश्यतु एकवारं कौमुद्यां। पक्षे भवः पक्ष्यः इति पक्ष इति सूत्रे अस्ति खलु शब्दः। सूत्रे यः पक्ष्यः इति शब्दः अस्ति तस्य व्युत्पत्तिं दर्शयति। तत्र दिगादित्वाद् यत् इति तत्र सूत्रमस्ति। दिगादित्वाद् यत् इति सूत्रेण तत्र यत् प्रत्ययः भवति। पश्यतु अत्र सूत्रं दर्शयामि अहं। दिगादिभ्यो यत् इति सूत्रं तद्धितप्रत्यये तद्धितरूपे अस्ति। दिगादिभ्यो यत् इति सूत्रं भवति। तत्र इदानीं भवतां पुरतः तत् सूत्रं दृश्यते। दिक् आदिभ्यः यत् इति प्रत्ययः। तर्हि पक्षे दिक् आदिषु अर्थेषु एतेन सूत्रेण तत्र पक्ष इति शब्दात् यत् प्रत्ययः भवति। अनेन सूत्रेण तेन पक्ष्य इति शब्दस्य व्युत्पत्तिः भवति। पक्ष्य इति सूत्रे यः पक्षशब्दः दत्तः तद् कथम् इति दर्शयितुम् आचार्यः तद् तत्र दर्शितवान्। तत्र तावदेव तत्र तस्मिन् विषये वक्तव्यमस्ति। इदानीं वयं तत्र गच्छामः। तत्र किमस्ति? पक्षे भवः पक्ष्यः दिगादित्वाद् यत् अभवत्। आर्यैः गृह्यते इति आर्यगृह्यः इति तस्य उदाहरणम्। आर्यैः गृह्यते इति आर्यगृह्यः इति तस्य उदाहरणम्। इत्युक्ते तत् आर्यपक्षाश्रितः इत्यर्थः। आर्यपक्षाश्रितः इत्यर्थः। यदा आर्येण गृह्यते इत्युक्ते आर्यैः गृह्यते इत्युक्ते तत्पक्षाश्रितः इत्यर्थः। तदेव तत्र दत्तं, तत्पक्षाश्रितः इति। तत्पक्षाश्रितः इति आर्यपक्षाश्रितः इति आर्यपक्षाश्रितः इत्यर्थः। आर्यपक्षाश्रितः इत्यर्थः तत्र भवति। पश्यतु तत्र आर्यगृह्य आर्य इति उपपदं भवति। ग्रहधातु एतत् सर्वं यथा पूर्वं वयम् अत्र कृतवन्तः। तत्र केवलं ग्राम इत्यस्य स्थाने अत्र किं भवति? आर्य इति भवति। बस् एतावदेव भवति। आर्यग्रह इति कारणं पूर्वरूप एकादेशः इत्यादिकं सर्वं यथा पूर्वं भवति। अस्तु, आर्यगृह्यम् इति आर्यगृह्य इति प्रातिपदिकं। तस्मात् सुप्रत्यये रुत्वे विसर्गे आर्यगृह्यम् इति तत्र रूपं भवति। इति एतत् सूत्रम् इदानीं सम्पूर्णं। तत्र पश्यतु, पदास्वैरि बाह्या पक्षेषु च एतत् सर्वं पूर्णं विवरणं जातं मया। इदानीं वयम् अग्रिमं सूत्रं प्रति गच्छामः। किं सूत्रमस्ति? तत्र विभाषा कृवृषोः इति अग्रिमं सूत्रं। विभाषा कृवृषोः इति अग्रिमं सूत्रं। तत्र सूत्रं पश्यामः। 2871 287
विपाशा कृवृषोः अत्र धातुद्वयं किं कृ धातु अनन्तरं वृष धातु इति धातुद्वय विषये तत्र अस्ति विवरणं कृवृषोः इति धातु तत्र द्विपदं सूत्रं तत्र कृ च वृष च तयोः इतरेतरयोगद्वन्द्वः तत्र कृ वृष इति अस्ति किं किमस्ति विभाषा इति प्रथमा एकवचनं कृ वृषोः इति षष्ठी द्विवचनं कृ तथा तत्र किं किमस्ति कृ अनन्तरं तयोः द्वयोः इतरेतरद्वन्द्वः कृ अनन्तरं वृष धातु ततः केप्पु प्रत्ययः भवति केप्पु प्रत्ययः भवति इत्यर्थः केप्पु प्रत्ययः भवति तत्र विकल्पेन केप्पु प्रत्ययः भवति यदा यदा अन्यधातु तत्र किं भवति विभाषा कृषुषोः इत्यत्र यदि कृत् नास्ति तर्हि तत्र किं भवति ऋहलोर्ण्यत् इति केप्पु प्रत्ययः नास्ति चेत् पक्षे किं भवति इति अग्रे पश्यामः तदग्रिमं सूत्रं तत्र प्रतिपादयति इदानीं स्पष्टं कृ धातु अनन्तरं वृष धातु एतेभ्यः किं भवति तत्र विकल्पेन तत्र केप्पु प्रत्ययः भवति इति उक्तं वस्तुतः ऋ अस्ति खलु कृ अस्ति चेत् ण्यत्तु भवितुम् अर्हति तेन कारणेन अत्र वैकल्पिकं रूपम् अनन्तरं वृष इति अस्ति चेत् ण्यत्तु भवितुम् अर्हति हलं दत्वात् तेन कारणेन उभयत्रापि अत्र केप्पु प्रत्ययः विकल्पेन विधीयते तर्हि रूपद्वयं भवति तत्र पश्यतु सूत्रार्थं पश्यतु कौमुद्यां तु सूत्रार्थः केवलं केप् स्यात् इति उक्तं केप् इति अनुवर्तते कृत् इति अनुवर्तते अन्य सर्व अनुवृत्ति यथा पूर्वं कारणं प्रकरणं तदेव अनुवर्तते इति कृत्वा कृञः वृषश्च विभाषया केप्पु प्रत्ययः भवति इति एवं रूपमस्ति तत्र करोतेः ण्यति प्राप्ते वर्षतेः ऋतुपथत्वात् नित्ये क्यपि प्राप्ते विभाषा अर्च्यते इति विभाषा भवति इत्यर्थः अर्थात् कृ धातोः ण्यत् प्रत्यये प्राप्ते वृष धातोः ऋतुपथत्वात् नित्ये क्यप् प्राप्ते अर्थात् नित्यं क्यप् भवितुम् अर्हति तत्र तर्हि उभयोः अपि वैकल्पिकत्वम् अत्र विधीयते अनेन सूत्रेण तत्र एवमस्ति शब्दाः तु परिचिताः शब्दाः भवन्ति यदा कृत्यम् इति शब्दः अस्ति तत्र मूलधातुः अस्ति कः धातुः अस्ति कृ इति धातु कृ धातोः कृञ्जकरणे इति धातु कृञ्जकरणे इति धातुः भवन्तः जानन्ति कृञ्जकरणे इति धातोः भुवादिगणे उभयपदी अस्ति करोति इत्यपि रूपमस्ति कुरुते इत्यपि रूपमस्ति उभयपदी तत्र किञ्चित् दोषः अस्ति अरे बाप्रे एतु महान् दोषः अस्ति भवन्तः न पश्यन्तु मुद्रणदोषः महान् मुद्रणदोषः तत्र अस्ति इति कृत्वा अहं पश्यामः वयं कृत्यम् इति कृ धातोः किं भवति पश्यामः कृ धातोः अनेन सूत्रेण केप् प्रत्ययः पश्यतु कृ केप् इति भवति अत्र केप् प्रत्यये यकारः अवशिष्यते अनन्तरं तत्र किं भवति पित् अस्ति धातु पित् अस्ति प्रत्ययः तेन कारणेन तत्र ह्रस्वस्य पिति कृति तुक् इति सूत्रेण तत्र तुक् आगमः भवति तुक् आगमः भवति चेत् किं भवति त इति अवशिष्यते तदनन्तरं य एवं भवति कृ त य इति भवति तुक् आगमः भवति खलु ह्रस्वस्य पिति कृति तुक् इति सूत्रं तदनन्तरं प्रातिपदिकं भवति एवं कृ त्य इति प्रातिपदिकं भवति तस्मात् प्रातिपदिकात् सुप्रत्ययः सुप्रत्ययस्य पुनः किं भवति रामादेशः तदनन्तरं पुनः अमादेशे पूर्वरूपे एकादेशे एवं भवति कृत्यम् इति रूपं भवति कृत्यम् इति रूपं भवति एवं प्रक्रिया अस्ति कृत्यम् इत्यस्य प्रक्रिया एवं भवति एवं तत्र कृत्यम् इति कृ धातोः विभाषा कृवृषोः इति अस्ति तदनन्तरम् अग्रिमधातुः अस्ति वृषधातुः अस्ति वृषधातोः रूपमपि वयम् एकवारं पश्यामः तत्र धातुः अस्ति
एकक्षणं वृष इति धातुः अस्ति वृषवर्षण इदा तत्र वृष तत्र शक्तिबन्धने इति तत्र अस्ति अनन्तरं वृष सेचन हिंसा तादृश यदा एतत् पश्यामः वयं वृष धातु वर्षति वर्षतः वर्षन्ति इति भुवादिगण धातु तत्र परस्मैपदी सकर्मक धातु सेट् तत्र वर्षति वर्षतः वर्षन्ति इति रूपं वृषु सेचन हिंसा संक्लेशनेषु इति धातुपाठे वृषु सेचन संक्लेशनाशु टू स्प्रिंकल टू किल टू डिस्ट्रॉय टू हर्ट एतेषु अर्थेषु वृष धातोः प्रयोगः भवति एतेषु अर्थेषु प्रयोगः भवति पश्यामः वयं कथं रूपं भवति इति एवमस्ति वृष वृष केप्प इति भवति वृष केप्प इति भवति चेत् तत्र किं भवति तत्र कृ इत्यस्य स्थाने वृष भवति तदपि टैपिङ्ग् अस्तु वृष यदा टैपिङ्ग् कर्तुं किञ्चित् कष्टं भवति मम अस्तु नाम भवन्तः एतत् इदानीं कर्तुं शक्नुवन्ति वृष या अनन्तरं वृष इति भवति धातु भवति वृष इति धातु अनन्तरं तुक् आगमः अनन्तरं य प्रत्ययः अस्ति तत् न क्षम्यतां तुक् आगमः न भवति खलु केवलं य प्रत्ययः भवति वृष या इति भवति वृषया इति भवति वृषया इति कृत्वा तत्र किमपि नास्ति तत्र वृष्यम् इति भवति कित् अस्ति खलु तेन कारणेन गुणवृद्धि इत्यादिकं किमपि न भवति वृष्य इति भवति वृष्य इत्यस्मात् पुनः सुप्रत्ययः भवति सुप्रत्ययानन्तरम् अमादेशः भवति सुप्रत्ययः अमादेशः पूर्वरूप एकादेशे वृष्यम् इति रूपं भवति पक्षे पक्षे किं भवति पक्षे इत्युक्त्वा तत्र आचार्यः अग्रिमसूत्रस्य आरम्भं करोति तत्र पक्षे इति उक्तं पक्षे इत्युक्त्वा अर्थात् यदा क्यप् अभावपक्षे अग्रिमं सूत्रमस्ति ऋहलोर्ण्यत् इति सूत्रमस्ति ऋहलोर्ण्यत् एतत् सूत्रं वयम् इदानीं यदा आरम्भदिनात् आरभ्य वयम् एतस्य सूत्रस्य विवरणं कुर्मः तेन कारणेन एतत् सूत्रं विशेषतया मया एवं एतत् करणीयं नास्ति ऋहलोर्ण्यत् इति सूत्रमस्ति तत्र ऋहलोर्ण्यत् इति सूत्रं ऋकारान्त ऋहलोः इति अस्ति ऋवर्णश्च हल्ट ऋवर्णश्च हल्च इति अस्ति ऋवर्णः च हल्च इति ऋवर्णः च हल्च तयोः इतरेतरयोगद्वन्द्वः तत्र किमस्ति ऋहल् इति ऋहलौ इति भवति ऋहलौ इति अस्ति तत्र किमस्ति तत्र ऋहलोः इति षष्ठी द्विवचनं तदनन्तरं पुनः ण्यत् इति प्रथमा एकवचनं ऋहलोर्ण्यत् इति तत्र कृत् इति अनुवर्तते अर्थात् ऋकारान्त धातुभ्यः तदनन्तरं पुनः ऋवर्णान्तात् धातोः अनन्तरं हलन्तात् च धातोः ण्यत् प्रत्ययः भवति इति अर्थः सूत्रार्थः स्पष्टः ऋवर्णान्तात् हलन्तात् च धातोः ण्यत् स्यात् इत्यर्थः यस्य धातोः अन्ते ऋ वर्णः भवति अन्यथा हलन्त सामान्य नियमः एषः तत्र ऋ वर्णान्तात् धातोः हलन्तात् च ण्यत् प्रत्ययः भवति इति तावदेव अस्ति तत्र तत्र एकम् उदाहरणं वयं पश्यामः तदनन्तरं भवन्तः स्वयं कर्तुं शक्नुवन्ति तेन कारणेन एकम् उदाहरणं कृत्वा एतत् सूत्रमपि वयं समापयामः धातोः ण्यत् स्यात् इति अस्ति तत्र कृ एव धातुं वयं स्वीकुर्मः कार्यमिति कृ धातु इदानीं मया प्रतिपादितमस्ति इति कृत्वा सरलमस्ति
तत्र पश्यतु कृ धातु कृ इति धातु तदनन्तरं ण्यत् प्रत्ययः ण्यत् प्रत्यये किम् अवशिष्यते या इति अवशिष्यते प्रत्ययः ण्यत् अस्ति ण्यत् प्रत्यये न इत् अस्ति ण्यत् प्रत्यये तकारः इत् अस्ति तेन एतद् णित् अस्ति णित् अस्ति इति कृत्वा तत्र किं भवति तत्र कृ धातु ऋहलोर्ण्यत् इति तत्र कृ धातु ऋहलोर्ण्यत् इति ण्यत् तदनन्तरं भवन्तः जानन्ति अचोञिणिति अचोञिणिति इति सूत्रमस्ति अचोञिणिति इति सूत्रम् अस्माभिः पूर्वं दृष्टमासीत् तत् सूत्रं तेन सूत्रेण अत्र वृद्धिः भवति वृद्धिः भवति चेत् किं भवति क आर् अनन्तरं य इति भवति क आर् य इति भवति तत्र ऋ इत्यस्य स्थाने वृद्धि तत्र रपरत्वं तर्हि क आर् य इति भवति राइट तदनन्तरं किं भवति वर्णमेलनं भवति संहिता भवति तत्र कार्य इति भवति प्रातिपदिकं तस्मात् सुप्रत्ययः तदनन्तरं सुप्रत्ययस्य तत्र अमादेशः तदनन्तरं तस्य पुनः पूर्वरूप एकादेशे किं भवति कार्यम् इति रूपं भवति कार्यम् इति रूपं भवति एतावदस्ति तदनन्तरं तत्र द्वितीयोदाहरणानि सन्ति तत्र कार्यम् अनन्तरं वर्ष्यम् अतः वृषधातुः अस्ति चेत् तत्र वर्ष्यम् इति भवति तत्र विभाषा कृञोः इति तत्र तत् श्वः पश्यामः वयम् इदानीं वयम् अत्र तिष्ठामः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शान्ति शान्ति शान्तिः।